तारानायक शेखराय जगदाधाराय धाराधरच्छायाधारक कंधराय गिरिजासंगैकशृङ्गारिणे नद्याशेखरिणे दृशातिलकिने नारायणेन स्त्रिणे नागैकङ्कणिने नगेन गृहिणे नाथाय तुभ्यं नमः। वयं पंचरात्र नाटकस्य प्रथमम् अंकम् अत्राक्ष्म। तत्र कौरवस्य आस्थाने निर्णयः कृतः विराटस्य गावः ग्रहणीयाः इति, गोग्रहणं कर्तव्यम्। तत्र शकुनेः उद्देशः कः इति चेत् तथा क्रियते चेत् तत्रत्याः पाण्डवाः बहिः आगच्छेयुः, तेषां प्रतिज्ञा न समाप्ता, अज्ञातवास प्रतिज्ञा न समाप्ता, अतः तेषां ग्रहणं यदि क्रियते तदानीं पुनः तेषां वरप्रेषणं शक्यते इति। किन्तु भीष्मः जानाति स्म एकं वर्षम् आवसितम् इति, अतः पञ्चरात्रम् अभ्युपगम्यताम् उक्त्वा पञ्चरात्राभ्यन्तरे पाण्डवानां सन्दर्शनं भविष्यति इति तेन चिन्तितम्। तथा च ते सर्वे भीष्मादयः सेनासमेताः विराटस्य नगरं गत्वा तत्र गवां ग्रहणं कुर्वन्ति इति स्थितिः। इदानीं द्वितीयाङ्कं पठामः। द्वितीयाङ्के आदौ प्रवेशकः वर्तते, विष्कम्भकवत् प्रवेशकः भवति। प्रवेशकस्तु नाद्येङ्के नीचपात्रप्रयोजितः इति वदन्ति, अतः अत्र नीचपात्राणामेव दर्शनं भवति। तस्य प्रथमाङ्के प्रयोगः न कर्तव्यः। नीचपात्राणि इति कथनात् ते सर्वे केवलं प्राकृतं भाषन्ते इत्यर्थः। तत्र कश्चन वृद्धगोपालकः आगच्छति, सः सर्वत्र दृष्ट्वा मम गावः अहीनवत्सः भवन्तु, अविधवाश्च गोपयुवतयः भवन्तु इत्यादिकम्, अस्माकं राजा विराटः एकच्छत्रपृथ्वीपतिर्भवतु इत्यादिकं वदति। तदनन्तरं तत्र गवां विषये गोपानां विषये सर्वं सम्यक् भवतु इत्यादिकं यदा सः वदति तदा गोमित्रकः नाम कश्चन गोपः तस्य गोपधारकाणां तारिकाणां व्याहरामि इति गोमित्रकम् आह्वयति। तत्र च तयोः सम्भाषणं यदा प्रवर्तते तदानीमेव तत्र दूरे रेणोः उत्पतनं दृश्यते। अतः सः आगत्य वदति, न खलु रेणुरेव शङ्खदुन्दुभिघोषः उत्पतितः इति वदति। एतादृशं सर्वमपि तत्र उत्पतितम् आकाशे। तस्मात् एतादृशसन्दर्भे दधिपिण्डपाण्डरैः छत्रैः घोटकशकटिकम् आरुह्य सर्वं घोषं विद्रवन्ति चोराः। एते वस्तुतः ते कौरवाः, भीष्मादयः। ते आगत्य अस्माकं गाः अपहर्तुम् इच्छन्ति इति सः वदति। ओ एवं वा, शरसम्पाताः उत्थिताः, तारकाः शीघ्रं पक्कणं प्रविशत। पक्कणः इति, पक्कणः शबरालयः इत्यमरः, शबराणाम् आलयः।
पक्कणः इति तत्र प्रविश्यताम् इति वदति। तदा तिष्ठत तिष्ठत एतत् सर्वमपि वृत्तान्तं महाराज विराटाय निवेदयिष्यामः इत्युक्त्वा एते गोपालकाः रङ्गात् निष्क्रान्ताः भवन्ति। एतेन अस्माभिः ज्ञायते कौरवाः सर्वे आगताः, तैः गोग्रहणं कर्तुम् आरब्धम्, एतच्च विराटाय निवेद्यते इति। तदनन्तरं भटः सर्वत्र घोषयति, भो भोः निवेद्यतां निवेद्यतां महाराजाय विराटेश्वराय। एता हि दस्युकर्म प्रच्छन्न विक्रमैः धार्तराष्ट्रैः क्रियन्ते गावः इति। दस्युकर्म प्रच्छन्न विक्रमैः, दस्यवः चोराः, चोराणां कर्म कर्तुं चोरवेषेण प्रच्छन्नतया कौरवाः एव आगताः, धार्तराष्ट्राः। तैः गावः क्रियन्ते अपह्रियन्ते। धृतैश्च वत्सैः व्यथितैश्च गोगणैः निरीक्षणात् त्रस्तमुखैश्च गोवृषैः कृतार्थनादा कुलितं समन्ततो गवांकुलं शोच्यं यः आकुलाकुलम्। यदा चोराः आगत्य बलात्कारेण गृह्णन्ति गाः, तदा गवाम् आकुलता जायते। अतः धृतैश्च वत्सैः, वत्साः ततः पलायन्ते, अभिद्रवणं कुर्वन्ति। व्यथितैश्च गोगणैः निरीक्षणत्रस्तमुखैश्च गोवृषैः, तत्र वृषभाः ये भवन्ति, गोवृषाः वृषभाः, तयेव रक्षन्ति, गवां कुलं रक्षन्ति। इदानीं तेषामपि त्रस्तमुखत्वं दृश्यते, तेपि भीताः। कृतार्थनाद आकुलितं समन्ततः गवाङ्कुलम् आर्तनादं कुर्वन्ति। सर्वाः गावः आर्तनादं कुर्वन्ति, अतः शोच्यमिह आकुलाकुलम् इति। किं धार्तराष्ट्रैरिति इति नेपथ्ये कश्चित् पृच्छति, आर्य अथ किम्? तदा काण्डुकीयः प्रविश्य वदति, सदृशमेतत् भ्रातृजनैश्वपि द्रोहिणाम् सज्जैश्चापैर्बद्धबोधाङ्गुलित्राः वर्मच्छन्नाः कल्पितस्यन्दनस्थाः वीर्योत्सिक्ताः युद्धसज्जाः कृतास्त्राः राज्ञो वैरं गोषु निर्यातयन्ति। काञ्चुकीयः वदति, सः ये आगताः ते सर्वे युद्धाय सिद्धाः आगताः। सज्जैः चापैः, चापाः धनुंषि, धनुंषि इदानीं सिद्धाः वर्तन्ते। सज्जैः चापैः बद्धबोधाङ्गुलित्राः, बोधाङ्गुलिः इति यदा शरः सन्धानीयः तदानीम् अङ्गुलीनां व्रणः मा भूदिति कृत्वा अङ्गुलित्रम्, अङ्गुलित्रायते इति अङ्गुलित्रम्, गोधावत् निर्मितं तत्, तादृशं गोधाङ्गुलित्रं धारितवन्तः। तस्मात् पूर्णयुद्धाय सन्नद्धाः सन्ति। वर्मच्छन्नाः, वर्म इति कवचं, वर्मच्छन्नाः तादृश कवचेन आच्छादिताः। कल्पितस्यन्दनस्थाः, ये स्यन्दनाः रथाः, स्यन्दनः रथः, स्यन्दने स्यन्दनश्च न साधारणः अपि तु कल्पितः, युद्धाय सज्जीकृतः। कल्पित स्यन्दनस्थाः एते कौरवाः वीर्योत्सिक्ताः युद्धसज्जाः कृतास्त्राः, अस्त्रमपि कृतवन्तः। राज्ञो वैरं गोषु निर्यातयन्ति। राज्ञी विराटे तेषां यद् वैरमस्ति तत् अत्र अशक्तासु गोषु ते पराक्रमं दर्शयन्ति।
जैसे न जन्म नक्षत्र क्रिया व्यापृतस्य महाराजस्य तात्पर्य अकाल निवेदन मन्यु वादयति। तस्मिन् दिने किम् अभूत् इति चेत् राज्ञः विराटस्य जन्मदिनं। तस्मात् जन्म नक्षत्र क्रियायां सः व्यापृतः विराटः। तादृशस्य महाराजस्य अकाले एवं गोग्रहणं भवति, शत्रवः आगताः इति निवेदनं न युज्यते। सः सन्तोषे वर्तते जन्मदिनमिति। मन्युः उत्पादयति, मन्युः कोपः, तस्य कोपम् उत्पादयति। तस्मात् पुण्याः अवसाने निवेदयिष्ये। पुण्याः कार्यं गृहाणाम् अस्तु पुण्याः इति पुरोहिताः वदन्ति खलु, तादृश पुण्याः कर्म इदानीं प्रचलति। तस्य कर्मणः अवसाने अहं निवेदयिष्यामि। तदानीं सुकालः भविष्यति, इदानीम् अकालः इति वदति। आर्या अधिपतति कार्यमिदं शीघ्रं निवेद्यताम्। तत्र शत्रवः आगताः, शस्त्रास्त्रसन्नद्धाः युद्धाय। इदानीं पुण्याः कालः गच्छतु, तदनन्तरं निवेदयिष्यामि इति वदति चेत् न युज्यते। अधिपतति कार्यमिदम्, इदं कार्यम् अधिपतति, कालातिपातः भवति, शीघ्रं निवेद्यताम्। तर्हि इदं निवेद्यते इति काचिकीयः। ततः प्रविशति राजा, राजा विराटः। मातावद्व्यथित विकीर्ण बालवत्साः गावो मे रथवर शङ्कया क्रियन्ते। वीरांसः चलवलयः सचन्दनार्द्रो निर्लज्जो मम चकरः कराणि भुङ्क्ते। एतत् तेन श्रुतमेव। एवं गावः क्रियन्ते कौरवैः इति विराटेन श्रुतं, विराटः जानाति। अतः वदति मातावत् व्यथित विकीर्ण बालवत्साः। वत्सेष्वपि अतीव अल्पवयसः वत्साः, बालवत्साः, व्यथिताः विकीर्णाश्च, इतस्ततः ते पलायिताः। गावो मे रथवरशङ्कया क्रियन्ते। एवं मम राज्यस्य गोषु क्रियमाणासु अहं तु प्रजाभ्यः करधनं स्वीकृत्य स्वीकृत्य भुञ्जे। एतद् अतीव लज्जाकरम्। अहं तु प्रजाभ्यः सर्वं स्वीकरोमि, प्रजारक्षणं न कृतवान् इति आत्मानमेव निन्दति विराटः। पीनांसः मम भुजः, पीनांसः चलवलयः, वलयः कर कङ्कणं करभूषणं, तादृश वलयस्यापि अत्र चलवलयः, चलन् वलयः, चलवलयः अथवा चलन्तः वलयाः यस्य सः चलवलयः पीनांसः स चन्दनार्द्रः, चन्दनेन चन्दनलेपेन आर्द्रः निर्लज्जः मम करः, मम हस्तः कराणि भुङ्क्ते। सर्वेभ्यः करधनं स्वीकृत्य स्वीकृत्य भुङ्क्ते। अतीव अयुक्तमिदं। जयसेन जयसेन भटः जयतु जयतु महाराज। अलम महाराज शब्देन जयतु जयतु महाराज है, मम स्थितिः कीदृशी स्यात्। अलम महाराज शब्देन अवधूतं मे क्षत्रियत्वं, मम क्षत्रियत्वं नष्टमेव। उच्यतां रणविस्तरः, तत्र किं जातं? कौरवाणाम् आगमनेन गोग्रहणेन रणविस्तरः कः जातः इति तद्विषये कथ्यताम्। केवलं महाराजा जयतु जयतु इति कथनेन किं प्रयोजनम्? न विस्तरार्हाणि विप्रियाणि, एष समासः। प्रियवृत्तान्तः विस्तरेण वक्तव्यः, अप्रियवृत्तान्तः संक्षेपेण वक्तव्यः। न विस्तरार्हाणि विप्रियाणि, एष समासः।
समासो नाम संक्षेपः एष संक्षेपः एकवर्णेषु गात्रेषु गवां स्यन्दनरेणुना कशापातेषु दृश्यन्ते नानावर्णविभक्तयः तत्र वस्तुतः गावः नाना काश्चित् नीला काश्चित् कपिलाः इति विविधवर्णाः किन्तु इदानीं किं जातमिति चेत् सेना आगता खलु तस्याः सेनायाः रेणुना सर्वेषाम् अपि गवां समानवर्णत्वं जातम् एकवर्णेषु गात्रेषु गवां स्यन्दनरेणुना तत्र गोपालकाः शीघ्रं शीघ्रं नगरं गम्यतामिति कषया गाः ताडयन्ति तस्मात् कषाघातेषु यत्र कषाघातः जातः तस्मिन् स्थले विभिन्नवर्णः दृश्यते अन्यत्र न दृश्यते कषापातेषु दृश्यन्ते नानावर्णविभक्तयः तेन हि तस्मात् इदानीं विराटस्य वीर्यं स्वदेशरक्षणं कर्तव्यं तनुरूपणय शीघ्रं कल्प्यतां स्यन्दनो मे मम गतिमनुयातु छन्दतो यस्य भक्तिः रणशिरसि गवार्थे नास्ति मोघ प्रयत्नो निधनमपि यश स्यात् मोक्षयित्वा तु धर्मः शीघ्रं मम धनुः उपनय आनय मम स्यन्दनः रथः कल्प्यतां सिद्धीक्रियताम् यस्य मयि भक्तिः अस्ति सः छन्दतः स्वेच्छया मम गतिम् अनुयातु यस्य भक्तिर्नास्ति सः न आगच्छतु यस्य मयि भक्तिः अस्ति यस्य राजभक्तिः अस्ति सः आगच्छतु रणशिरसि गवार्थे गवां धेनूनां कृते यः प्रयत्नः क्रियते तस्य व्यर्थत्वं कदापि न भवति निधनमपि यशः स्यात् मरणमपि यशसे भवति एवं गवामर्थे आत्मानं स्वप्राणान् त्यक्तवान् इति जनाः प्रशंसन्ति मोक्षयित्वा तु यदि गाः अहं मोक्षयिष्यामि तेषां मोक्षम् इति साधयिष्यामि तदानीं धर्मः महान् भवति तस्मात् मया तत्र युद्धाय गन्तव्यम् यदाज्ञापयति महाराजः इति भटः गच्छति भोः किन्नु खलु दुर्योधनस्य मामन्तरेण वैरं धार्तराष्ट्राः आगताः इति ज्ञातम् मया साकं तस्य वैरं नास्ति शत्रुत्वं नास्ति किमर्थं सः आगतः किन्नु खलु दुर्योधनस्य माम् अन्तरेण माम् उद्दिश्य किं वैरम् आह यज्ञम् अनुभवितुम् अनागतः इति तेन महान् यज्ञः कृतः सर्वेभ्यः राजभ्यः आह्वानं प्रेषितं बहवः गताः अहं तु न गतः तस्मात् तस्य वैरमिति चिन्तयामि कथम् अनुभवामि यज्ञम् अनुभवितुं मम मन एव नास्ति किमर्थमिति चेत् कीचकानां विनाशेन वयम् उन्नीतसन्तापाः संवृत्ताः बन्धूनां कीचकानां वधः जातः अतः अस्माकं सन्तापः तत्र वर्तते अस्मिन् सन्दर्भे यज्ञार्थम् आगत्य सन्तोषः अनुभूयते चेत् कथम् गच्छेत् अथवा परोक्षमपि पाण्डवानां स्निग्ध इति प्रत्यक्षम् अहं दुर्योधनेन साकं दुर्योधनेन साकं वैरं न कृतवान् तथापि प्रच्छन्नतया मम पक्षपातः पाण्डवेषु वर्तते इति सः जानाति अतः कारणात् सः आगतः स्यात् सर्वथा योद्धव्यं युद्धं तु कर्तव्यमेव हस्तिनपुरनिवासात् शीलज्ञो भगवान् दुर्योधनस्य तत्र यः युधिष्ठिरः तत्र
ब्राह्मण रूपेण भगवद रूपेण सन्यासी रूपेण स्थितः अयं पूर्वं हस्तिनावत्याम् आसीत् इति ज्ञायते तस्मात् अयं दुर्योधनस्य शीलं जानाति तस्य स्वभावं जानाति अतः तमेव पृच्छामि किमर्थम् आगतः स्यात् दुर्योधनः इति तं पृच्छामि अथवा कामं दुर्योधनस्यैषः न दोषम् अभिधास्यति अर्थित्वात् अपरिश्रमः पृच्छत्येव हि कार्यवान् अथवा आलोचयामि चेत् अयं दुर्योधनस्य दोषं कामं मुक्तकण्ठं न अभिधास्यति हस्तिनापुरतः आगतः स्वदेशस्य राज्ञः दोषम् अयं न वदति भगवान् न वदति तथापि किं करोमि मम अर्थित्वं वर्तते मम एतद् विषये जिज्ञासा वर्तते तस्मात् कार्यवान् पृच्छत्येव यदा किञ्चित् कार्यं साधनीयं तदा तस्य इष्टं वा भवतु श्रोतुः अनिष्टं वा भवतु अस्माभिः याचितव्यमेव तत्र अर्थना कर्तव्या एव तस्मात् भगवन्तं पृच्छामि तदा कोत्र जयतु महाराज भगवान् तावदा पूयता ततः प्रविशति भगवान् भगवान् नाम युधिष्ठिरः तादृश सन्यासी वेषे वर्तते किं खल्विदं तस्यापि आश्चर्यं गजेन्द्राः कल्प्यन्ते तुरगपतयो वर्णरचिताः रथाः सानूकर्षाः कृतपरिकराः समुद्योगं दृष्ट्वा भयम् अननुभूतं स्पृशति मां न खलु आत्मन्यस्तं कृतं कृतमतिरहं ते तु चपलाः अत्र विराटनगरे इदानीं किं जातम् इति वर्णयति गजेन्द्राः कल्प्यन्ते गजेन्द्राः हस्तिनः युद्धाय कल्प्यन्ते सिद्धीक्रियन्ते तुरगपतयः अश्वाः वर्मरचिताः तेषां रक्षार्थं वर्म कवचमपि धारयित्वा अश्वान् युद्धाय नयन्ति वर्मरचिताः रथाः सानूकर्षाः तेषाम् आकर्षणाय अश्वान् योजयित्वा सिद्धीकृताः रथाः कृतपरिकराः योधपुरुषाः सर्वे सैनिकाः परिकरं बद्ध्वा सिद्धाः तिष्ठन्ति समुद्योगं दृष्ट्वा एतत् सर्वं समुद्योगं दृष्ट्वा मम भयम् अननुभूतं मां स्पृशति पूर्वं कदापि अननुभूतं मां भयं स्पृशति भीतिः स्पृशति न खलु आत्मन्यस्तं कृतमतिरहं ते तु चपलाः अहं कृतवतिः मम सर्वदा मनः अचञ्चलं भवति ते तु चपलाः मम भ्रातरः ये सन्ति ते तु चपलाः ते किं वा कुर्वन्ति इति जयतु भगवान् जयतु विराटो भगवान् भगवन् अभिवादये इति राजा विराटः स्वस्ति भगवन् एतदासनम् आस्यताम् उपविश्य ओ राजन् उद्योगः प्रस्तुतः कस्मात् शरीर्न सन्तोषमिच्छति पीडयिष्यति सोत्सेकान् पीडितान् मोक्षयिष्यति अस्मिन् नगरे इदानीं सेनोद्योगः दृश्यते सर्वेपि सेनासन्नद्धिनः सज्जाः प्रस्थातुं सिद्धाः दृश्यन्ते श्रीः न सन्तोषमिच्छति सम्पद् यावती वर्तते तावता सन्तोषः नास्ति वा पीडयिष्यति सोत्सेकान् पीडितान् मोक्षयिष्यति श्रीः कदापि जनानां तृप्तिं नेच्छति ये उत्सेकसहिता उत्सेकः गर्वः सोत्सेकान् सगर्वान् न पीडयिष्यति पीडितान् श्रीः एव मोक्षयिष्यति किं जातमत्र भगवन् गोग्रहणात् अवमानितोऽस्मि अन्यदेशस्य जनाः अत्र आगत्य मम
दोषपदं गृहीतुं सिद्धाः सन्ति। अतः अहम् अवमानितः अस्मि, मम मानस्य हानिः जाता। केन कारणेन ते तथा कुर्वन्ति? धार्तराष्ट्रैः धृतराष्ट्रस्य पुत्रैः एतत् क्रियते। भगवान् तदा आत्मनि चिन्तयति, यथा विराटः न शृणोति, आत्मगतं स्वगतं वदति, को कष्टम्। एकोदकत्वं खलु नाम लोके मनस्विनां कंपयते मनांसि, वैरप्रियैस्तैः कृते अपराधे यत् सत्यम् अस्माभिरिव अपराधम्। धार्तराष्ट्राः आगताः। तस्मिन् लोके एकोदकत्वं नाम ज्ञातित्वं, ज्ञातिसम्बन्धः अतीव दुःखस्य कारणम्। एकोदकत्वं खलु नाम लोके मनस्विनां मनांसि कंपयते कंपयते, वैरप्रियैस्तैः कृते अपराधे। अस्माकं ये ज्ञातयः कौरवाः, तैः अपराधे कृते अस्माभिरेव अपराधः कृतो वा इति भावना भवति। इदानीं मम बन्धवः भ्रातरः, भ्राता चौर्यं कृतवान् इति चेत् अस्माकमपि अपमानमेव। तस्मात् एतादृश बन्धुत्वम् अतीव कष्टं। ते वैरप्रियाः, वैरमेव इच्छन्ति कौरवाः। तस्मात् यत्र क्वापि येन केनापि कारणेन ते युद्धार्थम् आगच्छन्ति। तस्मात् मयैव अपराधं किम् इति मम चिन्ता भवति। भगवान् किमिदानीं विचार्यते? एतत् स्वगतं सः वदति आत्मानं प्रति। तस्मात् किमिदानीं भवता विचार्यते? न खलु किञ्चित् तेषाम् उत्सुकः, तेषां गवाम् अहम् उत्सुकः, तेषां विषये मम चिन्ता जाता। अद्य प्रभृति निवृत्ता भविष्यन्ति इति शक्तोपि युधिष्ठिरो हर्षयति, अहं न हर्षयामि। स एव युधिष्ठिरः पुरस्ताद् वर्तते इति विराटो न जानाति। तस्य सन्यासी वेषः वर्तते, कोऽपि सन्यासी काङ्कभट्टः इति चिन्तयति। सः वदति अद्य प्रभृति निभृताः भविष्यन्ति, ते शत्रवः प्रच्छन्नाः गमिष्यन्ति। युधिष्ठिरः यदा तैः दोषः कृतः तदा क्षमां दत्तवान्, युद्धाय न गतः। किन्तु अहं तथा न करिष्यामि, न मर्शयामि, न सहिष्ये, अहं युद्धमेव करिष्यामि। भगवान् आत्मगतं पुनः आत्मगतमेव उक्तम्। अद्येदानीं पर्णशय्या च भूमौ राज्यभ्रंशो द्रौपदी दर्शनं वा वेषान्यत्वं संश्रितानां निवासः सर्वं श्लाघ्यं यत् क्षमा ज्ञायते मे। मया किं किम् अनुभूतं? पर्णशय्या, शयनार्थम् अरण्ये पत्राणाम् उपरि मया शयनं कृतं। पर्णशय्या। राज्यभ्रंशः, राज्यात् मोक्षः। द्रौपदी दर्शनं वा, द्रौपदीं सभायां ते अवमानितवन्तः, तदपि वेषान्यत्वम्। इदानीं कङ्कभट्टस्य वेषं धृत्वा अहमत्र निवसामि। संश्रितानाम् अस्माकं निवासः आश्रितवत्। यैः राजभिः सर्वेभ्यः आश्रयः पूर्वं दत्तः, तैः राजभिः इदानीम् आश्रितरूपेण वासः। एतत् सर्वमपि श्लाघ्यम् इत्येव अहं मन्ये। किमर्थमिति चेत् यत् क्षमा ज्ञायते मे, अनेनापि विराटेन युधिष्ठिरः क्षमाम् आश्रितवान्, अहं क्षमां न आश्रयामि इति उक्तं खलु।
तस्मात् मम क्षमागुणः लोके प्रसिद्धः। तस्मात् यद् यत् कष्टम् अनुभूतं तत् सर्वं युक्तमेव। तदा भटः प्रविश्य वदति, जयतु महाराजः, अथ किं चेष्टते दुर्योधनः, कां चेष्टां करोति? न खलु दुर्योधन एव पृथिव्यां राजानः सर्वे प्राप्ताः। केवलं दुर्योधनः एकः आगत्य अत्र गोग्रहणं न कृतवान्, किन्तु यावन्तः श्रेष्ठाः राजानः वर्तन्ते ते सर्वे तत्र आगताः। द्रोणश्च, भीष्मश्च, जयद्रथश्च, शल्यः, अंगराजः, शकुनिः, कृपश्च तेषां रथोत्कम्पचलत् पताकैर्भग्नाः ध्वजैरेव वयं न बाणैः। एते सर्वे आगताः, नाम्ना सर्वान् उद्दिशति। तेषां रथस्य उपरि याः पताकाः सन्ति, ध्वजाः सन्ति, तेषां वस्त्रैः यदा रथः वेगेन आगच्छति तदा ध्वजस्य पटः पटपटा इति शब्दं करोति। तादृशैः पटैरेव वयं जिताः, वयम् आगताः, न बाणैः, बाणान् न प्रयुक्तवन्तः, ध्वजपटैरेव वयं भग्नाः एवमत्र आगताः इति। भग्नाः ध्वजैरेव वयं न बाणैः। तत्र भीष्मस्य नाम श्रुत्वा विराटः तस्मिन् क्षणे उत्थाय अञ्जलिं कृत्वा, किं तत्र भवान् कार्ययोपि प्राप्तः, सः शत्रुपक्षे वर्ततां नाम, सापि वृद्धः, शक्तिवृद्धः, ज्ञानवृद्धः, तस्मात् समुदाचारानुसारेण उत्थाय अञ्जलिं करोति। विष्णुः आगतः। भगवान् युधिष्ठिरः वदति, साधु धर्षितेनापि नातिक्रान्तः सदाचारः। अयं यद्यपि तैः दर्शितः, आङ्ग्लभाषायां देर् इति पदं वर्तते, देर् नाट् टच् मी, तथा धृष् इति अयमेव धातुः। सः धर्षितः, तथापि समुदाचारः नातिक्रान्तः, संप्रदायं न भग्नवान्, श्रेष्ठान् ज्येष्ठान् सः गौरवेण पश्यति। विराटः आत्मगतं वदति, भोः किमर्थं खलु सम्प्राप्तः कुरूणां गुरुरुत्तमः शङ्के तीर्णा प्रतिज्ञेति स्मारणं क्रियते मम। गुरूणां श्रेष्ठः ज्येष्ठः वरिष्ठः भीष्मः किमर्थम् आगतः एतादृश अल्पगोग्रहणाय? सः स्वयम् आगतः इति चेत् मां प्रति सूचनां ददाति। 13 वर्षाणां वासः समाप्तः, अतः इदानीं बहिः आगमनेपि दोषः नास्ति इति सूचयितुं सः आगतः। शङ्के तीर्णा प्रतिज्ञेति स्मारणं क्रियते मम। राजा गोत्र जयतु महाराजः। सूतस्तावदाहूयतां। सूतः सारथी, सूतः क्षत्ता च सारथिः। सारथिः मम रथस्य सारथिः आनीयताम् यदा ज्ञापयति महाराज। सूतः आगच्छति, जयत्वायुष्मान् रथमानय शीघ्रं मे श्लाघ्य प्राप्तो रणातिथिः तोषयिष्ये शरैर्भीष्मं येष्यामि इत्यमनोरथ। देव सुन्दरं वदति विराटः, शीघ्रं मे रथम् आनय। रणातिथिः प्राप्तः, भोजनातिथिः न, रणातिथिः आगतः। सः अपि श्लाघ्यः, तादृशेन साकं रणं करोमि चेत् मयैव कीर्तिः वर्धिष्यति। भीष्मेण साकम् अयं युद्धं कृतवान् इति। शरैः
बाणैः भीष्मम् अहं तोषयिष्यामि, सन्तुष्टं करिष्यामि। जेष्यामि इत्यमनोऽर्थः। भीष्मं जेष्यामि इति मम गर्वः नास्ति, तादृशः मनोऽर्थः। किन्तु तेन साकं योत्स्ये, युद्धेन तं तोषयिष्यामि, एतावत्तु अहं करिष्यामि। यदाज्ञापयत्यायुष्मान् सूतेन सारथिना सर्वदापि रथी आयुष्मान् इति सम्बोधनीयः। सः नाटकस्य नियमः। यः कोऽपि सूतः भवतु सः रथिनं प्रति, युद्धाय यः रथी गच्छति तं प्रति आयुष्मन् इति सम्बोधनं कर्तव्यम्। किमर्थमिति चेत् युद्धाय यो गच्छति तस्य आयुः संशयितम्, अतः तव आयुः वर्धताम् इति दृष्ट्या आयुष्मन् इत्येव सम्बोधनीयम्। विपूणां सैन्यभेदेषु यस्ते परिचितोऽर्थः रथचर्यां बहिष्कर्तुं तमस्थायोत्तरो गतः। तव रथः यः अस्ति सर्वदा पूर्वं युद्धेषु शत्रूणां भेदाय उपयुक्तः, भेदनाय उपयुक्तः, सः रथः उत्तरेण नीतः। उत्तरः, तव पुत्रः उत्तरः युद्धाय तेन रथेन गतः, सः रथः नास्ति। रथचर्यां बहिष्कर्तुं, बहिः रथचर्यां कर्तुं तम् आस्थाय उत्तरो गतः। कथं निर्यातः कुमारः, युवा अल्पवयाः, सः एतादृशैः साकं गतो वा, का गतिः पुत्रस्य इति तस्य चिन्ता। कथं निर्यातः कुमारः, भगवान् ओ राजन् संवार्यतां कुमारः, रक्षतां सः, प्रथमं तव पुत्रस्य रक्षा भवतु। ते तु तत्र कर्णः, जयद्रथः, भीष्मः, द्रोणः इति तैः साकम् अयम् एकाकी युद्धाय गच्छति चेत् तस्य का गतिः। सः रक्ष्यतां, सम्पाद्यताम्, आच्छाद्यतां, रक्ष्यताम्। अगणितगुणदोषो युद्धतीक्ष्णश्च बाल्यात् न च दहति न कञ्चित् न कश्चित् सन्निकृष्टो नास्ति। अथ च परिहरन्ते धार्तराष्ट्राः न किञ्चित् न खलु परिभवात्ते युद्धदोषान् ब्रवीमि। अयम् उत्तरः बाल्ये वर्तते, अतः युद्धे कः गुणः अस्ति, कः दोषः अस्ति इति न गणयति। तत् युद्धं भवति वा, अहमेव गमिष्यामि, युद्धं करिष्यामि इति गतवान्। अगणितगुणदोष युद्धतीक्ष्णश्च बाल्यात्, बाल्यकारणात् शीघ्रं युद्धं करिष्यामि, सर्वान् जेष्यामि इति भ्रान्तिः तस्य वर्तते। न च वहति न कञ्चित् सन्निकृष्टो, न च दहति न कञ्चित् सन्निकृष्टो रणाग्निः। रणाग्निः युद्धरूपः अग्निः, समीपे यः यः आगच्छति तं सर्वं दहति। कञ्चित् न दहति इति न, कमपि न दहति इति न, अथवा कश्चित् रणाग्निः सन्निकृष्टः सन् न दहति इति नास्ति, तस्मात् सः सर्वान् दहत्येव। अथ च परिहरन्ते धार्तराष्ट्राः न किञ्चित्। यः कोऽपि उपायः अस्ति, योग्यो वा अयोग्यो, धन्यो वा अधन्यो, सर्वमपि उपायं प्रयुज्यते। अयं बालकः अस्य हननं न कर्तव्यम् इति तेन चिन्तयन्ति। एवं भवान् कथयति किं, मम पुत्रः किं न शूरः इति भवान् चिन्तयति चेत् वदामि, न खलु परिभवात्ते, तव परिभवं कर्तुम् अहम् एवं न वदामि, प्रथमं पुत्रं रक्षा इति न वदामि, युद्धदोषान् ब्रवीमि। एते सर्वे
युद्धे वर्तमान तस्मात् अहं प्रति तव पुत्रस्य शक्तिः अल्पीयसे इति भावेन न वदामि किन्तु युद्धे एतादृशं सम्भवति अतः सः रक्ष्यताम् इति वदामि तेन हि शीघ्रम् अन्यो रथः कल्प्यताम् मम यः रथः सः उत्तरेण नीतः सः अन्यः रथः सज्जीकृतः अनीयताम् यदा ज्ञापयत्यायुष्मान् अथवा यही तावत् आयुष्मन् अयमस्मि त्वमिदानीं कुमारस्य किन्न वाहितवान् अनुज्ञातोऽसि किं तेन न राज्ञां सारथिर्भवान् मम रथस्य सर्वदा त्वं सारथि यदा उत्तरः युद्धार्थं गतः तस्य सारथिरूपेण त्वं किमर्थं न गतवान् तव कर्तव्यं तत् खलु त्वमिदानीं किमारस्य किन्न वाहितवान् अनुज्ञातोऽसि किं तेन सः त्वम् अत्र मा भूः अन्यः मम सारथिः इति उक्तवान् किम् अनुज्ञातोऽसि किं तेन न राज्ञां सारथिर्भवान् त्वं राज्ञां सारथि तस्मात् त्वया एव सः वाहनीयः आसीत् तदानीं सः वदति प्रसीदतु आयुष्मान् रथं कल्पयित्वा सूतसमुदाचारेण उपस्थितः कर्म यदा उत्तरः युद्धार्थं निर्यातः तदा रथं सज्जीकृत्य अहम् तत्र गतः अहमेव रथं वाहयिष्यामि किन्तु कुमारेण किन्नु तत् परिहासार्थं किन्नु तत्र अस्ति कौशलं माम् अतिक्रम्य सारथ्ये विनियुक्ता बृहन्नला बृहन्नला मम सारथिर्भवतु इति उत्तरः तां स्वेन साकं नीतवान् किं हास्यार्थं सः तथा करोति सः बृहन्नला इति नपुंसकरूपेण वर्तते इति सर्वे जानन्ति किन्नु तत् परिहासार्थम् अथवा किन्नु तत्र अस्ति कौशलं बृहन्नलायां रथचालनकौशल्यं रथचालननैपुण्यं वर्तते इति अहं न जानामि माम् अतिक्रम्य मां दूरे कृत्वा सारथ्ये बृहन्नला विनियुक्ता उत्तरेण तस्मात् अहम् अत्र स्थितोऽस्मि भगवान् वदति इदानीं भगवान् जानाति बृहन्नला यदि सारथिरूपेण गच्छति तर्हि अर्जुन एव तत्र तस्मात् उत्तरकुमारस्य रक्षा भविष्यति तस्य कोऽपि अपायः न जायते इति युधिष्ठिरः जानाति किन्तु तथा वक्तुं न शक्नोति तस्मात् वदति अलमलं सम्भ्रमेण यदि स्वचक्रोद्धते रेणुदुर्दिनं रथं समास्थाय गता बृहन्नला परान् क्षणैः नेमिरवैर्निवारयन् विनापि बाणान् रथ एव जेष्यति बृहन्नला रथचालनायां कीदृशी निपुणा इति चेत् तत्र उत्तरेण एकोऽपि शरः न भोक्तव्यः स्वयं रथ परिवर्तनेनैव शत्रवः ध्वस्ताः भविष्यन्ति यदि स्वचक्रोद्धतरेणुदुर्दिनं रथं समास्थाय गता बृहन्नला परान् क्षणैः नेमिरवैः रथस्य नेमिः इति वर्तते तादृश नेमि रवैः शब्दैः निवारयन् विनापि बाणान् रथ एव जेष्यते तेन हि शीघ्रम् अन्योऽर्थः कल्प्यताम् यदा ज्ञापयत्यायुष्मान् तदा कश्चन भटः तत्र आगतः सः वदति भग्नः खलु कुमारस्य रथः कुमारः येन रथेन सः न दृश्यते वापि भग्नः कथं भग्नो नाम क्रोधिमर्हति महाराजः भग्नः इति नष्टः इति नास्ति किन्तु अदृश्यो जातः बहुभिः समराभिज्ञैः आच्छिन्नो अश्वपथपरैः भग्नो वाहनलोभेन श्मशानाभिमुखो तत्र
वस्तुतः किं जातम् इति चेत् पाण्डवानाम् आयुधानि श्मशाने वृक्षस्य उपरि शमीवृक्षस्य उपरि बद्धानि तत्रत्यं गाण्डीवं स्वीकर्तुं बृहन्नला नाम अर्जुनः तत्र रथं नीतवान् श्मशानाभिमुखो रथः भग्नः इति अन्ये जनाः चिन्तयन्ति किमर्थं श्मशानं प्रति गच्छति बहुभिः समराभिः आच्छिन्नो अश्वत्थः परैः यः पन्थाः अन्यैः आश्रितः तादृशं पन्थानं परित्यज्य श्मशानाभिमुखः अयं रथः गतः भगवान् जानाति आत्मगतम् आह अत्र खलु गाण्डीवं श्मशाने शमीवृक्षस्य उपरि गाण्डीवं वर्तते तद् गाण्डीवं स्वीकर्तुम् अर्जुनः तत्र श्मशानाभिमुखः गतः ओ राजन् निमित्तं किञ्चित् उत्पन्नं श्मशानाभिमुखे रथे धार्तराष्ट्राः स्थिता यत्र श्मशानं तद् भविष्यति यदि बृहन्नलया वाहितः रथः श्मशानाभिमुखं गच्छति तर्हि यत्र स्थले धार्तराष्ट्राः स्थिताः तत् स्थलमेव श्मशानं भविष्यति मा भैषीः भगवन् अकाले स्वस्थवाक्यं मन्युमुत्पादयति तया परिहासः क्रियते किं मम पुत्रस्य रथः श्मशानाभिमुखः जातः इति चेत् हास्यरूपेण यदि श्मशानाभिमुखः अस्माकं रथः गच्छति तेषां स्थलं श्मशानं भविष्यति इति कथं युज्यते एतत् परिहासः कर्तव्यः योग्ये काले अस्मिन् अकाले परिहासः क्रियते चेत् कोपः उत्पद्यते मन्युः उत्पद्यते अलं मन्युना कदाचित् अमृतं मन्युना अलं मन्युः मा भूत् अहं ब्राह्मणः कदापि अनृतं पूर्वं नोक्तवान् अतः इदानीमपि सत्यमेव मया अस्ति एतत् गच्छ भूयो ज्ञायतां वृत्तान्तः इति घटं प्रति वदति तत्र किं जातं श्मशानं प्रति रथः गतः तदुत्तरत्र कः वृत्तान्तः जातः इति ज्ञायताम् यदा ज्ञापयति महाराजः निष्कासयति कोनु खल्वेष सहसा कंपयन्निव मेदिनी नदीस्रोत इवावित्थः क्षणात् संवर्तते ध्वनिः कोऽयं ध्वनिः इदानीम् उत्पद्यते समस्तां वसुन्धरां समस्तां पृथिवीं कंपयन्निव अयं शब्दः उत्पद्यते नदीस्रोत इवावित्थः क्षणात् संवर्तते ध्वनिः सहसा पूर्वसूचनां विना यदि एकस्मिन् क्षणे एव नदी प्रवाहः समीपे आगच्छति तदानीं श्रूयते खलु शब्दः तादृशः शब्दः श्रूयते अस्य मूलं किमर्थम् अयं ध्वनिः इति गत्वा ज्ञायताम् जयतु महाराजः श्मशानात् मुहूर्तविश्रान्ततुरगेण कुमारेण तु जयतु महाराजः श्मशानं प्रति गतम् अयं रथः श्मशानं प्रति गतः किन्तु क्षणमात्र विश्रान्तिं तत्र स्वीकृत्य पुनः रणाभिमुखः रथः जातः कुमारेण तु एष माम् अमृतवादिनं न कुर्यात् इति वदति भगवान् भटः वदति एकस्मिन् क्षणे किं जातम् कृता नीला नागा शरशत निपातेन कपिला हयो वा योधो वा न वहति न कश्चित् शरचतम् शरैस्तम्भीभूताः शरपरिकराः स्यन्दनवराः शरैश्छन्ना मार्गाः स्रवति धनुरुग्रां शरनदीम्
उत्तरस्य रथः तत्र गतः कौरवान् कृते एकस्मिन् क्षणे एव शरवृष्टिः तत्र सञ्जाता तथा किमभूत् कृताः नीलाः नागाः शरशतनिपातेन कपिलाः नागाः गजाः गजानां वर्णः नीलः किन्तु शतानां तत्र तेषां शरीरे पातेन तेषां वर्णः कपिलवर्णः सञ्जातः रक्तस्य स्रावणेन कपिलवर्णः सञ्जातः हयो वा योधो वा न वहति न कश्चित् शरशतम् यावन्तः योधाः प्रतिपक्षे वर्तन्ते यावन्तः अश्वाः वर्तन्ते शरशतम् अवहन् एकोऽपि न अवशिष्टः एकैकस्यापि उपरि शरशतं पतितम् अर्जुनेन प्रेषिताः शराः तत्र एकैकस्मिन्नपि पतिताः शरैः स्तम्भीभूताः शरपरिकराः स्यन्दनवराः शरैश्छन्नाः मार्गाः स्रवति धनुरुग्रां शरनदीम् उत्तरस्यैव अयं पराक्रमः इति भटानां चिन्ता तत्र धनुः उग्रां शरनदीं सृजति भगवान् आत्मगतम् एतदक्षयतूणीत्वं येन शक्रस्य खाण्डवे यावत्यः पतिता खाराः तावन्तः प्रेषिताः शराः अहं जानामि अयं पराक्रमः अर्जुनस्य कृते अग्निना गाण्डीवं दत्तम् अक्षयतूणीरम् अक्षयतूणीरम् तत्र यावतः शरान् सः आनयति तावतः पुनः पुनः भवन्त्येव अक्षयतूणीरम् एतत् अक्षयतूणीत्वं यदेव करोति एतदक्षयतूणीत्वं येन शक्रस्य खाण्डवे तत्र खाण्डववनं दग्धुम् अग्निः तत्र सिद्धः आसीत् अग्निः ज्वलति तम् अग्निं शमयितुं शक्रः इन्द्रः वृष्टिधाराः तत्र पातयति अर्जुनः तथा शरान् प्रयुक्तवान् यथा एकः बिन्दुरपि तत्र भूमौ न पतितः तदेव अत्र कृतम् अर्जुनस्य अतः शत्रवः तत्र स्तम्भीभूताः यावत्यः पतिताः ताराः खाण्डवस्य वनस्य उपरि तावन्तः प्रेषिताः शराः एतदेव अक्षयतूणीत्वं तादृश अक्षयतूणीरत्वेन अयम् अर्जुनः एवं पराक्रमं करोति इति आत्मगतं वदति बहिः न वदति अथ परेषु इदानीं को वृत्तान्तः परेषु शत्रुषु कौरवेषु कः वृत्तान्तः जातः अप्रत्यक्षं हि तत्र मे अहं न जानामि तत्र किं किं जातम् इति न प्रत्यक्षं मम प्रवृत्तिपुरुषाः कथयन्ति प्रवृत्तिः नाम वार्ता वार्ता प्रवृत्तिर्वृत्तान्तः इत्यमरः तस्मात् प्रवृत्तिपुरुषाः वार्ताहराः ये वार्तां वक्तुमेव स्थिताः भवन्ति ते इदानीं पत्रिकाकाराः इति कथयन्ति तादृशाः वदन्ति धनुर्घोषं द्रोणस्तदिदमिति बुद्ध्वा प्रतिगतः ध्वजे बाणं दृष्ट्वा कृतमिति न भीष्मः प्रहरति शरैर्भग्नः कर्णः किमिदमिति च अन्ये नृपतयो भयेप्येको बाल्यात् न भयम् अभिमन्युर्गणयति मया पूर्वमेव उक्तम् अभिमन्युः अस्मिन् काले पाण्डवानाम् अरण्यवासकाले अज्ञातवासकाले अभिमन्युः कौरवैः सह तिष्ठति स्म तस्मात् कौरवैः साकं सः अपि युद्धाय आगतः तत्र मम पित्रा साकं
युद्धं करोमि इति तेन न ज्ञातम्। एकैकस्यापि कथा का जाता। धनुर्घोषं श्रुत्वा द्रोणः तदिदमिति उक्त्वा प्रतिगतः। मम शिष्यस्य अर्जुनस्य धनुर्घोषः अन्यस्य कस्यापि एतादृशः अहङ्कारः नास्ति इति ज्ञात्वा प्रतिगत निवृत्तः सः द्रोणः। ध्वजे बाणं दृष्ट्वा कृतम् अलम् इति भीष्मः न प्रारभते। अर्जुन एव वर्तते, तेन साकं किं युद्धम् इति कृत्वा भीष्मः न प्रारभते। शरैर्भग्नः कर्णः, अर्जुनस्य शरैः कर्णः भग्नः सम्पूर्णतया नष्टः। किमिदमिति च अन्ये नृपतयः। किमिदम् अत्र विराटस्य नगरे एतादृशः वीरः को वर्तते, किमिदम् अनिरीक्षितं जातम् इति अन्ये नृपतयः दुरङ्गताः। भयेपि एकः बाल्यात् भयम् अभिमन्युः। अभिमन्युः तस्य इदानीमपि बाल्यं, सः बाल्यात् भयं न गणयति, युद्धं करोति, सः एकः, अन्ये सर्वे पतिताः। भगवान् तदा कथम् अभिमन्युः प्राप्तः? तेन अभिमन्युः युद्धाय आगच्छति इति न निरीक्षितम्। कथम् अभिमन्युः प्राप्तः? ओ राजन्, युध्यते यदि सौभद्रः तेजोग्निर्वंशयोर्द्वयोः सारथि प्रेष्यतामन्यः विक्लवात्र बृहन्नलः। यदि सौभद्रः, सुभद्रायाः अपत्यं पुमान् सौभद्रः, सौभद्रः यदि युध्यते सः कीदृशः? द्वयोः वंशयोः तेजोग्निः। पाण्डवानां वंशस्य श्रीकृष्णवंशस्य च अयं तेजोग्निः। सः यदि युध्यते बृहन्नला विकला भविष्यति, विक्लवा भविष्यति। अन्यैः दैवतैर्वा राक्षसैर्वा मानुषैर्वा योद्धुं शक्नोति, किन्तु अभिमन्युः पुरस्तात् तिष्ठति। पुत्रः खलु, पुत्रस्य सा तत्र विक्लवा भविष्यति, तस्मात् अन्यः सारथिः तत्र प्रेष्यताम्। मा भवान् एवं मा ब्रूहि। विराटस्य कोपः। मम पुत्रेण भीष्मादयः दूरे क्षिप्ताः, द्रोणः अपि पलायितः, कर्णः भग्नः पतति। एवं स्थिते कः अभिमन्युर्नाम? भीष्मं रामशरैरभिन्नकवचं द्रोणं च मन्त्रायुधं कृत्वा कर्णचेत्कृतौ च विमुखौ शेषाश्च तान् कृपान्। मम पुत्रः किं किं कृतवान्? रामशरैः अभिन्नकवचं। रामः परशुरामः, अत्र न दाशरथी रामः, अपितु परशुरामः। परशुरामेण साकं भीष्मस्य युद्धं सञ्जातम्। तत्र अम्बा तिरस्कृता भीष्मेण। सा अम्बा परशुरामस्य शरणं गता। तं बोधयित्वा तं तव पतिं करिष्यामि इति परशुरामः युद्धाय आगतः। तदा भीष्मस्य परशुरामस्य च, परशुरामः गुरुः, भीष्मः शिष्यः। भीष्मः क्षत्रियः, परशुरामः पूर्वस्मिन् युगे आसीत्। तादृशः तयोः युद्धं सञ्जातम्। तादृशयुद्धे परशुरामोऽपि भीष्मस्य कवचं भेदितुं न शशाक। तादृश परशुरामशरानपि यः भीष्मः सेहे, तादृशं भीष्ममपि मम पुत्रः
दूरं प्रेषितः दूरं प्रेषितवान् भीष्मं रामशरैरभिन्नकवचं तम् एकमेव न द्रोणं च मन्त्रायुधं तस्य आयुधानि सर्वाणि मन्त्रैः सह आगच्छन्ति मन्त्रास्त्राणि जानाति तादृशं द्रोणमपि कृत्वा कर्णजयद्रथौ च विमुखौ कर्णश्च जयद्रथश्च शेषाश्च तान् नृपान् बहवः नृपाः बहवः राजानः तान् सर्वान् राज्ञः दूरे क्षिप्त्वा सौभद्रं स्वशरैः न दर्शयति किम् मम पुत्र सौभद्रः अभिमन्युः तस्य का गणना स्वशरैः न दर्शयति किम् पितुः प्रत्ययात् अस्य अभिमन्योः पिता अर्जुनः इति चिन्तयित्वा तं दर्शयितुं किम् उत्तरः बिभेति न कदापि बिभेति संसृष्टोऽपि वयसि अभावसदृशं तुल्यं वयो रक्षति यदि तौ द्वावपि परस्परं युज्येते तदानीमपि समानं वयः उत्तरस्य अभिमन्युश्च समानं वयः इति कृत्वा स्नेहभावः तत्र उत्पद्यते सः स्नेहभावः एव एकम् अपरस्मात् रक्षति तस्मात् मम चिन्ता नास्ति युध्यताम् उत्तरः अयम् अङ्कः अतीव स्वारस्यमयः दीर्घः वर्तते अत्र षष्ट्यधिकानि पद्यानि वर्तन्ते अतः अन्यस्यां खण्डायाम् अवशिष्टं वयं रक्षामः एकैकस्यापि श्लोकस्य अर्थमाधुर्यम् अधिकं वर्तते अतः परस्तात् एतावत् वीक्षिष्यामि कृत्वा विरमामि